వెంకటేశ గోవింద శ్రీనివాస గోవింద శ్రీ వెంకటేశ గోవింద. సమర్చాసక్తభక్తౌ గరక్షీ నివసతు హృదये मे स्वाङ्ग्रे भक्तिं वितन्वन् आसनमन्त्रस्य पृथिव्या मेरुपृष्ठऋषिः सुतलं छन्दः श्रीकूर्मो देवता आसने विनियोगः हृद्वित्वया धृता लोका देवी त्वं विष्णुना धृता पञ्चधारयमां देवी पवित्रं कुरु चासनम् अशेष जगदाधारमनन्तं कूर्मरूपिणम् आसनस्य विसिद्ध्यर्थमात्मानं तं भजे हरिम्। अनन्तासनाय नमः, यं योगासनाय नमः, विमलासनाय नमः, कूर्मासनाय नमः। प्रणवस्य परब्रह्म ऋषिः देवी गायत्री छन्दः परमात्मा देवता प्राणायामे विनियोगः। ॐ भूः ॐ भुवः ओं सुवः ओं महः ओं जनः ओं तपः ओं सत्यं ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओमापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्वरोम्। शुभाभ्यां शुभे शोभने अभ्युदय मुहूर्ते श्री गोविंद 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 महाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे शकाब्दे मेरोर्दक्षिणदिग्भागे तुण्डीरमण्डले काञ्चीप्रदेशे वेङ्कटाचलक्षेत्रे श्रीकृष्णा कावेर्योः मध्यप्रदेशे अस्मिन् वर्तमाने व्यवहारिकचान्द्रमानेन प्रभवादिषष्टिसंवत्सराणां मध्ये श्रीक्रोधिनाम संवत्सरे दक्षिणायने वर्षऋतौ श्रावणमासे शुक्लपक्षे दशम्यां शुभतिथौ वासरः वासरस्तु सौम्यवासरयुक्ता अनुराधा नक्षत्रयुक्तायां शुभयोगशुभकरण एवं गुणविशेषण विशिष्टायाम् अस्यां दशम्यां शुभतिथौ श्रीभगवदाज्ञया भगवत्कैङ्कर्यरूपं श्रीमन्नारायण प्रीत्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीभौमनीलासमेतस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य एतत् शेषाचलनिवासिनः श्री श्रीनिवासस्वामिनः प्रीत्यर्थं लोककल्याणार्थम् अस्मिन् दिव्यालये अयं संवत्सरकाले क्रियमाण नित्यनैमित्तिकार्चनयोः अज्ञानात् अर्धलोपत्वात् मन्त्रहीनत्वात् क्रियाहीनत्वात् द्रव्यहीनत्वात् न्यूनातिरिक्तव्यत्यस्त उपचारकरणात् यो दोषसमजनितद्दोषपरिहारद्वारा सम्पूर्ण अर्चनाफलसिद्ध्यर्थं सर्वेषां यजमानानां दातॄणां कार्यकर्तॄणां भक्तजनानाम् आचार्यार्चकपाचकपरिचारकादीनां सर्वकामानां फलसिद्ध्यर्थं समस्तसन्मङ्गला अवाप्त्यर्थं राजाराष्ट्रग्रामाभिवृद्ध्यर्थं सर्वदोषोपशमनार्थं लोकक्षेमार्थं प्रायश्चित्तरूपं श्रीवैखानसभगवच्छास्त्रोक्तमार्गेण क्रियमाण त्रिदिनाद्वरप्रयुक्त पवित्रोत्सवकर्मणि पूर्वेद्योहोरात्रौ अद्य क्रियमाण मेदिनी पूजा मृत्सङ्ग्रहण अङ्कुरारोपण बीजावापन वेदारम्भादि समस्तकर्मसो खनित्रादि सर्वोपकरण द्रव्यशुद्ध्यर्थं वृद्ध्यर्थं शान्त्यर्थम् अभ्युदयार्थं च सद्भिर्महाजनैः सह सुपुण्याः कर्म करिष्यन् आदौ निर्विघ्नेन परसमाप्त्यर्थं विश्वक्सेनाराधनं करिष्ये तदङ्गकर्काराधनं करिष्ये। ॐ धारासप्तशतमानशेषु सरस्सरित्सु परिपूरितेषु इदमापः शिवा शिवतमा शान्ता शान्ततमा शुभा शुभतमा पूता पूततमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसा। ब्रह्म पवित्रेण भूता सूर्यस्य रश्मिभिः एते शतं वरुणये सहस्रं विष्णुर्विश्वे देवा मुञ्चन्तु मरुतस्वस्या अरुणमावाहयामि मावाहयामि। करके पाञ्चभौतिकमावाहयामि पृष्ठे पृथिवीमावाहयामि कुक्षौ आकाशमावाहयामि कंठे अपहमावाहयामि कूर्चे सरस्वतीमावाहयामि धारायां वायुमावाहयामि गन्धे पृथिवीमावाहयामि पुष्पे फुल्लमावाहयामि धूपे बृहस्पतिमावाहयामि दीपे श्रियमावाहयामि अक्षते काश्यपमावाहयामि तण्डुले रविमावाहयामि आवाहितवरुणदेवताभ्यो नमः। पुष्पेण पुष्पेण आसनं परिकल्पयामि। वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनं समर्पयामि पुण्यपुष्पैः पूजयामि। वरुणाय नमः प्रचेतसे नमः रक्ताम्बराय नमः यादस्पतये नमः नानाविध परिमलपत्र पुष्पाक्षतानि समर्पयामि। वरुणाय नमः धूपमाघ्रापयामि। वरुणाय नमः दीपं दर्शयामि। अर्घ्यं समर्पयामि आचमनं समर्पयामि गुडोपहारं निवेदयामि पानीयं समर्पयामि ताम्बूलं समर्पयामि वरुणाय नमः नीराजनं दर्शयामि। ॐ सुधीश्वराय विद्महे पाशहस्ताय धीमहि। वरुणाय नमः सर्वोपचारान् समर्पयामि। సర్వతీర్థజనం పుణ్యం పావనం పుష్టికారణం విష్ణుపాదోద్భవం శుద్ధం సర్వమంగళదాయినా। నిర్విఘ్నేన పరిసమాప్త్యర్థం విశ్వక్సేనారాధనం కరిష్యే। ఓం విశ్వక్సేనం చతుర్బాహుం శంఖచక్ర సమన్వితం జగాపతిం శృంగకేతుం సుపుష్పరథవాహనం పూర్వాషాఢోద్భవం దేవం దక్షిణాముఖమర్చకేత్। పద్మాకార మండలే ఓం నిత్యానపాగినమావాహయామి తత్పత్నీం సూత్రవతీమావాహయామి వామే జగామావాహయామి। విశ్వక్సేనాయ నమః ఇదమాసనం। విశ్వక్సేనాయ నమః పాద్యం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆచమనం సమర్పయామి పుణ్యపుష్పై పూజయామి। పుణ్యపుష్పై పూజయామి। సూత్రవతే జగాచయిత శ్రీ విశ్వక్సేనాయ నమః ధూపమాఘ్రాపయామి। విశ్వక్సేనాయ నమః దీపం దర్శయామి అర్ఘ్యం సమర్పయామి ఆచమనం సమర్పయామి ఫలోపహారం నివేదయామి పానీయం సమర్పయామి తాంబూలం సమర్పయామి। సూత్రవతే జగాచయిత శ్రీ విశ్వక్సేనాయ నమః నీరాజనం దర్శయామి। విశ్వక్సేన స్మృతో రాజా భగవాన్ సర్వకర్మణః కర్మణాం విఘ్నశాంతయే ఆరంభే కర్మణాం పుష్టి విజ్ఞానాం పరిసమాప్త్యత। విశ్వక్సేనస్య పూజనం। పుణ్యం పుణ్యాహం వాచయిష్యే వాచయామి। పుణ్యాహం కరోమి। అస్తు। ప్రజాపతి ప్రగతాం ఎందు ఘోరాణి చాం ఎందు పాపాని చాం ఎంద్వా ఈతయః। వర్ధంతాం వర్ధంతాం శుభాని। ఎందు ఘోరాణి చాం ఎందు పాపాని చాం ఎంద్వా ఈతయః। వర్ధంతాం వర్ధంతాం శుభాని। ఎందు ఘోరాణి చాం ఎందు పాపాని చాం ఎందు ఈతయః। వర్ధంతాం వర్ధంతాం శుభాని। అవంతునోగతో విష్ణుర్విచక్రమే పృథివ్యా సప్తధామభిః నమో నమస్య వాగోసురే। చక్రమే విష్ణుర్గోపాదాభ్యః ధర్మాణి ధారయన్నో కర్మాణి పశ్యతగతో వ్రతాని పస్పతే యుజ్య సఖా పరమం పదకం సదా పశ్యంతి సూరయః చక్షురాతతం సస్యమింధతే విష్ణోర్యత్పరమం పదం ద్రవిణసస్సురస్య ద్రవిణోదాసనరస్య ప్రియం సత్ దీర్ఘమాయుః పశ్చాత్తాత్ సవితా పురస్తాత్ సవితోత్తరాత్తాత్ సవితా ధరాత్తాత్ భవతి జాయమానోన్నాం కేతురజసామేత్యగ్రే దేవేభ్యో దధాత్యాయం చంద్రమా స్థిరతి దీర్ఘమాయుః పరంతే మే అప్యాకామ్యాని దీర్ఘమాయుః శతం హేమంతాన్ శతము వసంతాన్ చంద్రాగ్ని సవితా బృహస్పతి శతాడుషాభిషేమం పునర్దుః దేవవసవ సౌమ్య శశతస్రో దేవేరదరాశ్రవిష్టా యజ్ఞం పాదురజః పరస్తాత్ సంవత్సరేణమృతగ్స్వస్తి హిరణ్యరూపస్య హిరణ్య సందృగపాం నపాసేదు హిరణ్యవర్ణ పరయోనే నిషద్యా హిరణ్యదాదర్యనమస్మై మస్తామం మంత్రం సరదేహోపయాతం యశోరపం మధుఘోష్మతరా భూతాశోऽశ్వినో కామపత్రా సర్వం రాజానం వరుణమగ్నిమన్వారభామహే ఇంద్రావరుణాసౌ మనసమతృప్తం నాగశోషం పుష్టిం భూతిమస్మాసు దత్తం దీర్ఘాయుత్వాయ ప్రతిరన్నాయుః శ్రియం వయోజద్రభ్యో దదాతి శ్రియం వసానామృతత్వమాగం భవంతి సత్యా సమిధా వితత్రౌ। రాకాయ। ध्रुवाया सरस्वती इन्द्राणीमपौतये वरुणानीं स्वस्तये कीर्णामन्यमानो मर्त्यं मर्त्यो जोहवेमि। जातवेदो यशो अस्मासु धैः प्रजाभिरग्ने अमृतत्वमस्याः। लोकं सुकृते जातवेद उलोकमग्ने कृणवस्यो नमः। अश्विनगोसपुत्रिणं वीरवन्तं गोमन्तगो रयिर्नशते स्वस्ति। प्रजां मे गोपाय अमृतत्वाय जीवसे। जाताञ्जनिष्यमानां चामृते सत्ये प्रतिष्ठिता। मानं पृथिवीर्द्यामने हसकं सुशर्माणमदितगं सुप्रणीते। दैवीर्नामकुस्मरित्रामनागसमस्रवन्ती मारुहेमा स्वस्तये। शतायुधाय शतवीर्याय शतोदये अभिमातिशाहे। यो नः शरदो अनीतानिन्द्रो नेशतति दुरितानि विश्वा। दक्षिणावतां विमानचित्रा दक्षिणावतां सूर्यासः दक्षिणावन्तोऽमृतं भजन्ते दक्षिणावन्तः प्रतिदन्न आयुः। कर्णे विष्णुयामदेवा भद्रं पश्येमाक्षभिर्यजत्राः। स्तुष्टवांसस्तनोभिर्व्यशमदेवहितयदायुः। सर्वोन्निदेवायत्राणश्चक्राधरसन्तनोमा। पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीर्षतायुर्गन्तोः। प्रतिनिरन्तरिक्षपतिर्माता सपिता सपुत्रः। विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वा। तत्कुर्वेदो यदा वै सूर्य उदेति यावति तत्र सूर्यो गच्छेत्। जगन्यं पश्येत्। यावति कुर्वीत यत्काली स्यात्। एव कुरुते। भोः अद्य पूर्वोक्तयवङ्गुणविशेषणविशिष्टायां स्यां दशम्यां शुभतिथौ श्रीभगवदाग्न्या भगवत्कैङ्कर्यरूपं श्रीमन्नारायणप्रीत्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीभूमणीलासमेतस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य एतत् शेषाचलनिवासिनः श्रीश्रीनिवासस्वामिनः प्रीत्यर्थं लोककल्याणार्थम् अस्मिन्नालये अयं संवत्सरे कृतसमस्तदोषप्रायश्चित्तार्थं श्रीवैखानसभगवच्छास्त्रोक्तमार्गेण क्रियमाण त्रिदिनाद्वरप्रयुक्त पवित्रोत्सवकर्मणि पूर्वेद्युः रात्रौ अद्य क्रियमाण मेदिनी पूजा मृत्सङ्ग्रहण अङ्कुरारोपण बीजावापन वेदारम्भादि समस्तकर्मसु सर्वोपकरणद्रव्यशुद्ध्यर्थं सर्वत्र प्रोक्षणार्थं क्रियमाण पुण्याः भगवद्यजनकर्मणि पुण्याहं भवन्तो ओ ब्रवन्तो। पुण्याहं कर्मणोऽस्तु। पुण्याहं भवन्तो ओ ब्रवन्तो। पुण्याहं कर्मणोऽस्तु। भवन्तो ओ पुण्याहं कर्मणोऽस्तु। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः। अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ भोः अद्य पूर्वोक्तयवङ्गुणविशेषणविशिष्टायाम् अस्यां दशम्यां शुभतिथौ श्रीभगवदाग्न्या भगवत्कैङ्कर्यरूपं श्रीमन्नारायणप्रीत्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीभूमणीलासमेतस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य एतत् शेषाचलनिवासिनः श्रीश्रीनिवासस्वामिनः प्रीत्यर्थं लोककल्याणार्थम् अस्मिन्नालये अयं संवत्सरकाले कृतसमस्तदोषप्रायश्चित्तार्थं श्रीवैखानसभगवच्छास्त्रोक्तमार्गेण क्रियमाण त्रिदिनाद्वरप्रयुक्त पवित्रोत्सवकर्मणि पूर्वेद्युः रात्रौ अद्य क्रियमाण समस्तकर्मसु खनित्रादि सर्वोपकरणद्रव्यशुद्ध्यर्थं कर्माभ्युदयार्थं सर्वत्र प्रोक्षणार्थं क्रियमाण पुण्याः भगवद्यजनकर्मणि स्वस्तिं भवन्तो ओ ब्रवन्तो। कर्मणे स्वस्ति। भवन्तो ओ ब्रवन्तो। कर्मणे स्वस्ति। भवन्तो ओ कर्मणे स्वस्ति। नमसो भद्या मित्रं देवं मित्रेयणोऽसु। जीवेम शरदस्वीराः। त्रीणि सवानि त्रीणि सवनानि वीर्य एषु लोकेषु प्रतिष्ठति। ॐ भोः अद्य पूर्वोक्त एवं गुणविशेषणविशिष्टायां अस्यां दशम्यां शुभतिथौ श्रीभगवदाग्न्या भगवत्कैङ्कर्यरूपं श्रीमन्नारायणप्रीत्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीभौमनीलासमेतस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य एतत् शेषाचलनिवासिनः श्रीश्रीनिवासस्वामिनः प्रीत्यर्थं लोककल्याणार्थम्। अस्मिन्नालये अयं संवत्सरकाले कृत समस्तदोषप्रायश्चित्तार्थं श्रीवैखानस भगवच्छास्त्रोक्तमार्गेण क्रियमाण त्रिदिनाद्वरपयुक्त पवित्रोत्सवकर्मणि पूर्वेद्युहोरात्रौ अद्य क्रियमाण मेदिनी पूजा मृत्सङ्ग्रहण अङ्कुरारोपण बीजावापन वेदारम्भादि समस्तकर्मसो खनित्रादि सर्वोपकरण द्रव्यशुद्ध्यर्थं सर्वत्र प्रोक्षणार्थं क्रियमाण पुण्याः भगवद्यजनकर्मणि अर्ध्यं भवन्तो ब्रवन्तो अर्ध्यं भवन्तो ब्रवन्तो अर्ध्यं भवन्तो समृद्धिः पुण्याहं समृद्धिः भोगस्य क्षया गजन्वथा हिरण्यवर्णाश्रिजगपावकाया सुजातः कश्यपोगास्मिन्द्रः। या सागुं राजावनो याति मध्ये सत्यानृते अपपश्यन्यमानाः। या सां देवादिवि कृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति। शिवेन मा चक्षुषा पश्यता पश्यपया तनुवोपस्पृशदत्वचं मे। सम्प्रयतीरः वनदता हते सुता वरुणेन ता श्रीभगं समवल्गता। कामज्ञस्यन्तमानावीवरत मोहितो। देवो देवो अप्यतिष्ठस्यन्तमानागथा वशो। आपो भद्रा विपरीताप आसुरग्नि सोमो बिभ्रत्यापयित्वा। घोषो गच्छति वाङ्मासा। ओहिष्ठामयोपवस्तान ऊर्जे दधातना। शिवतमो रसस्तस्य भाजगते हनः। भोगस्य स्वान्तरिक्षे तस्वपृथिव्या सम्भव ब्रह्मवर्चसमसि ब्रह्मवर्चसा गत्वा पवित्रेण विचर्षणीयो देव जनाः विश्व आयवः। कृत्वा कृतोगुं वृणो पवित्रमन्तरा पुनीमहे देवसवितः पवित्रेण सवेन च ब्रह्म पुनीमहे। देवी पुनवी देव्या स्तवो वीतपृष्ठाय स्यामपतयोरगीना। प्राणेन श्रोमयो भो पुनीता वन्मभिः पुनाहिमा देवा पुनरा येनापो दिव्यङ्गशः दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे। पावमानीरध्येति सर्वगुं सपोतमश्नाति पावमानीर्यो अध्येति तस्मै सरस्वती दुहे पावमानी स्वस्तयनी समृतो रसः पावमानीर्दिशन्तु नः कामान् समर्थयन्तु नः समाहुताः पावमानी स्वस्तयनी कृतश्च्युतः समृतो रसः मृतगोहिता देवा पवित्रेण आत्मानं पुनते सदा सहस्रधारेण पावमान्यः पुनन्तु मा पत्यं पवित्रो शतोऽद्यामनो हिरण्मयं ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे। सुनीते सह पुनातो सस्या वरुणः समीक्ष्या राजा प्रभृमाभिपुनातु मा जातवेदामोद्ययन्त्या पुनातु संयोरावृणीमहे यज्ञाय यज्ञपतये देवी स्वस्तिरस्तु नः। मानुषेभ्यः ऊर्ध्वं भेषजम् अस्तु त्रिपदे। दुष्पदे शान्ति शान्ति। शान्तिः प्राच्यां देवार्चितो मार्जयन्तां दक्षिणायां शिशिमासाः मार्जयन्तां प्रतीच्यां शिशिगृहाः मार्जयन्तां उदीच्यां शिष्याभोषधयो वनस्पतयो मार्जयन्तामूर्ध्वायां यज्ञसंवत्सरो यज्ञपतिर्मार्जयन्तामहोधारैर्नागेभ्यो मार्जयन्ताम् मनोरणीयान् महतो महतो महीयानात्मा गुहायां निहितोऽस्य जन्तोः समकृतं पश्यत वेद लोको धातुः प्रसादात् महिमानमीशं सप्त प्राणा प्रभवन्ति तस्मात् सप्तादिजसमिधः सप्तजिह्वाः सप्त इमे लोकानि रुजरन्ति प्राणा गुहाशया निहिताः सप्त सप्त अतः समुद्रागिरगश्च सर्वेऽस्मात् स्यन्धन्ते सिन्धवः सर्वरूपाः। अतश्च विश्वाभूतस्तिष्ठत्यन्तरात्मा। वरुणाय नमः, विश्वक्सेनाय नमः, पुनः पात्यर्घ्य ఓం వరుణాయ నమః విశ్వక్సేనాయ విశ్వక్సేనాయ నమః యదా సుమదా స్థానం ప్రవేశయామి శోభనార్థం క్షేమాయ పునరాగమనాయ చ. पूर्वोक्तयवङ्गन विशेषण विशिष्टा अस्यां दशम्यां सपदौ श्री भगवदाज्ञया भगवत्कैङ्कर्यरूपं श्रीमन्नारायण प्रीत्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रीगपदे पुरुषोत्तमस्य श्रीभौमनीला समेतस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य एतत् शेषाचलनिवासिनः श्रीनिवासस्वामिनः प्रीत्यर्थं लोककल्याणार्थम् अस्मिन्नालये अयं संवत्सरे कृत समस्तदोषप्रायश्चित्तार्थं श्रीवैकानस भगवच्छास्त्रोक्तमार्गेण क्रियमाण त्रिदिनाध्वरप्रयुक्त पवित्रोत्सवकर्मणि पूर्वेद्युहोरात्रौ भृत्सङ्ग्रहणार्थं मेदिनी पूजां करिष्ये। ఓం శుచీవో హవ్యామరుత శుచీనాగుం శుచగం హినాం యద్భరగం శుచిభ్యः ఋతేన సత్యమృతధాపాయం శుచజన్మానः పావకా. ఓం మేదినీ దేవి వసుంధరా స్యాత్ వసుధా దేవి వాసవి బ్రహ్మవర్చసర్ణాం స్తోత్రం యశ్వర్మణः. ఆయాతు భగవతి హరణీ శ్యామవర్ణా సకనా ససైన్యా శ్రీ పరమపురుష సహాయ సహదేవతాభిరమణ్యతాం యా నీలోత్పలాసనా నీలోత్పలహస్తాం మహాచాతకవాహినీ నిత్యమృషభిష్టాగామినీం నీలోత్పలనేత్రీం భగవతీం లం ఓం హరణీమావాహయామి పౌష్ణీమావాహయామి శోణీమావాహయామి, మహీమావాహయామి. మేదిన్యై నమః ఇదమాసనం ఓం భూమానంతోగ్రే భువనస్య గోప్తా వామభీషంచమరామరాశ్చ ఓం చక్రమావాహయామి సుదర్శనమావాహయామి సహస్రవిగతమావాహయామి అనపాయనమావాహయామి చక్రాయ నమః ఇదమా ఆగ్నేయోగస్మాత్ యజామహే త్వా విశ్వేశదా త్వమహితో శంభో వైరాజంతే సుఖదన్నిదత్తా. ఓం విశ్వక్సేనమావాహయామి శాంతమావాహయామి అనమావాహయామి అమితమావాహయామి విశ్వక్సేనాయ నమః ఇదమాసన. ఓం శతధారగుం హిరణ్మయగుం సోమోఘమాస్తే తరదుత్వహన్నః విశ్వన్నో ను దదాత్ సుదైనో. ఓం కర్ణమావాహయామి పక్షిరాజమావాహయామి సువర్ణపక్షమావాహయామి ఖగాధిపతిమావాహయామి గరుడాయ నమః ఇదమాసనం ఓం షన్నో నిధత్తాం తపసో జిహత్తాం పురాయ. ఓం శేషమావాహయామి నాగరాజమావాహయామి సహస్రమావాహయామి నాగరాజమావాహయామి శేషాయ నమః ఇదమాస ఫణిత్రే ఓం షన్నో నిధత్తాం తపసో జిహత్తాం స్వయం పురగ్నే మృతయే పురాయ. ఓం శేషమావాహయామి సహస్రీర్షమావాహయామి అనంతమావాహయామి, నాగరాజమావాహయామి శేషాయ నమః ఇదమాసనం ఆవాహిత మృత్సంగ్రహణ దేవతాభ్యో నమః పుష్పేణ ఆసనం పరికల్పయామి మేదిన్యై నమః చక్రాయ నమః విశ్వక్సేనాయ నమః గరుడాయ నమః శేషాయ నమః పుష్పేణ ఆసనం. ప్రకల్పయామి పాద్యం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆచమనం సమర్పయామి పుణ్యపుష్పై పూజయామి మేదిన్యై నమః చక్రాయ నమః శేషాయ నమః గరుడాయ నమః విశ్వక్సేనాయ నమః నానావిధ పరిమళపత్ర పుష్పాక్షతాని సమర్పయామి. మేదన్యే నమః. ఆవాహిత మృత్సంగ్రహణ దేవతాభ్యో నమః. ధూపమాగ్రాపయామి. ఇమే ధూపా సురభినో దివ్యధూపా దివాసితాః పూతా బ్రహ్మ పవిత్రేణ పూతా సూర్యస్య రశ్మిభిः. జ్యోతిశ్చ దేవానాం తేజస్య సతత ప్రభః ప్రభాస్కరో మహాతేజో దీపోయం ప్రతిగృహ్యతాం. మృత్సంగ్రహణ దేవతాభ్యో నమః. దీపం దర్శయామి. ఫలోపహారం నివేదయామి పానీయం తాంబూలం సమర్పయామి. మేదన్యే నమః. గంధమాలేపయామి. మేదిన్యై నమః. ఆభరణైరలంకరోమి. మృత్సంగ్రహణ దేవతాభ్యో నమః. నీరాజనం దర్శయామి. ఆవాహితేభ్యో మృత్సంగ్రహణ దేవతాభ్యో నమః. సర్వోపచారాన్ సమర్పయామి. ఓం భూమిర్భూమ్నాద్యోర్వర్ణాంతరిక్షం మహిత్వా ఉపస్థే దేవ్యదిదేగ్నిమన్నాదమన్నాద్యాయాదధే ఆయంగౌ పృష్ణిరగ్రమీదసన్మాతరం పునః పితరంజ ప్రయం స్వః త్రిగుణశ్రద్ధావిరాజతి వాక్పదంగాయ శుశ్రియే ప్రత్యస్య వాక్యుభిः అస్య ప్రాణాదపానత్యంతశ్చరతి రోదనా వ్యఖ్యన్మహిషः సువः యద్వా క్రుద్ధः పరోపమన్యునాయతపత్య సుకల్పమగ్నే దత్తవమునస్తోద్దీపయామసి యత్తే మన్యపరోపస్య పృథివీమనుదధ్వసే ఆదిత్యా విశ్వే తద్దేవాపదమశ్చ సమాభరన్ మేదినీ దేవీ వసుంధరా స్యాత్ వసుధా దేవీ వాసవీ బ్రహ్మవర్చస పితృణా శ్రోత్రం చక్షుర్మణః దేవీ హిరణ్యగర్భిణీ దేవీ ప్రసోదరీ సదనే సత్యాజనే సీతా సముద్రవతీ సావిత్రీ హనో దేవీ మహ్యవీ మహాధరణీ మహోధ్యతిష్ఠా శృంగే శృంగే యజ్ఞే యజ్ఞే విభీషణీ ఇంద్రపత్నీ వ్యాపినీ సురసరయః వాయుపతి జలశయనీ శ్రియంధారాజా సత్యంధో పరిమేదినీ సోపరిధత్తంగాయ విష్ణుపత్నీ మహీ దేవీం మాధవీ మాధవప్రియా లక్ష్మీ ప్రియసఖీం దేవీం నమామ్యచ్యుతవల్లభా ధనుర్ధరాయై విద్మహే సర్వసిద్ధై చ ధీమహి తన్నో ధరాః ప్రచోదయాత్. శృణ్వంతి శ్రోణామ అమృతస్య గోపా పుణ్యామస్య ఉపశృణోమి వాచం మహీం దేవీం విష్ణుపత్నీమజోర్యా ప్రతీకీమేనాగుం హవిషా యజామహ త్రేధా విష్ణుదుర్గాయో విచక్రమే మహీం దివం పృథివీమంతరిక్షం తच्छోణీతి శ్రవ ఇच्छమానా పుణ్యదుశ్లోకం యజమానాయ కృణ్వతి గృణాహి కృతవతి సవితరాధిపత్యైః పయస్పతేనంత్యాశానోऽस्तु ధ్రువాదిశాం విష్ణుపత్న్యఘోరస్యేషానా సహసో యామనోతా బృహస్పతిర్మాతరిష్వోత వాయుः సంధువానా వాత అభినో గృణन्तు విశంభో దివో ధరుణः పృథివ్యాः స్యేషానా జగతో విష్ణుపత్నీ. ఓం శ్రీ భూ సఖ్యై చ విద్మహే విష్ణుపత్న్యై చ ధీమహి తన్నో నీలా ప్రచోదయాత్. स्वामिनः स्वस्ति मन्त्रार्था सत्या सफला सन्त्विते भवन्तो महान्तो न गृह्णन्तु तथास्तु। देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीभवमणिलासमेतस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य एतत् शेषाचलनिवासिनः श्री श्रीनिवासस्वामिनः प्रीत्यर्थं लोककल्याणार्थं श्रीवैखानस भगवच्चास्त्रोक्तमार्गेण क्रियमाण त्रिदिनाद्वरप्रयुक्ता पवित्रोत्सवकर्मणि पूर्वेद्योहोरात्रौ मृत्सङ्ग्रहण अङ्कुरारोपण आरम्भमुहूर्त समुहूर्तोऽस्मिते भवन्तो महान्तो न गृह्णन्तु तत् मृत्सङ्ग्रहणकाले तल्लग्नापेक्षया आदित्यादीनां नवानां ग्रहाणां शुभ आनुकूल्यं भूयादिते भवन्तो महान्तो न गृह्णन्तु उत्तरे शुभकर्मणि अविघ्नमस्तु। त्वाङ्खनामि पृथिवीमवर्तुः मुदायुक्ता भवदेवानां देवस्य तस्येदं वैष्णवं भवनं देववाहिनी पांसून् प्रेष्यामि भवन्ति मेऽभिवृद्धये यः सखा विष्णोर्वरदो वराणां कर्ता च मोनाशुशिशीनां वीरो वीराणामागमिष्यतु त्वं सर्वं कारय वरदो वरस्य त्वत्प्रसादात् सिद्धोऽहं सिद्धिं गच्छामि शरणं प्रपद्ये। त्वामेव विघ्नार्थमविघ्नं भवतु सिद्धं शुक्रमाः सन्तु सुनीताश्चापः सूचयतां वरुणः शुभाशुभं पातु मां वरुणो नित्यो रक्ताम्बरो जलेश्वरः। अमितत्वत्प्रसादेन सर्वे देवा प्रसीदन्तु। आयातु भगवान् ब्रह्मा अस्मिन् लोके हितङ्करः नित्योऽस्मिन् निर्मले पद्मे रम्यतां ऋषिभिः सह इदं ब्रह्मणा पूर्णं तु तमारुह्य देवाः सूचयन्तु शुभाशुभम् उपगता सूचयन्तु देवाः। आयातु भगवान् विश्वकर्मा विशतु बुद्धिं ममाविशतु स एव निर्णयतां कर्म प्रथमं विराट् बध्नातु द्वितीयागुं सप्तर्षयस्तेषां प्रसादादविघ्नमस्तु अस्याङ्गदेवाः प्रविशन्त्विदं पुष्ट्यै भवन्तु सोऽहं करोमि दिव्यं कर्म कारयन्तु देवाः। వాద్యం. శ్రీవేంకటాచలాధీశం శ్రియాధ్యాసితవక్షసం శ్రుతచేతనమందారం శ్రీనివాసమహం భజే. శ్రీవారి పవిత్రోత్సవాల్లో భాగంగా భూమాదేవి యొక్క చిత్రాన్ని మృత్తికతో వేసి ఆ మృత్తికలో కూడా ఆ విశేష ఆరాధన జరిగిన తరువాత ఈ యొక్క దివ్యమైనటువంటి అమ్మవారి యొక్క సమస్త లోకానికి చైతన్యం ఇచ్చేటువంటి ఆ స్తన్యమును అనుగ్రహించేటువంటి ఆ పై ఎదలను అలాగే జగన భాగముల్లో ఉండేటువంటి మట్టిని స్వీకరించారు. ఆ స్వీకరించిన మట్టిని హరితవర్ణమైనటువంటి వస్త్రంలో ఉంచుకుని పరమ పవిత్రంగా పుష్పాలంకరణ చేసి ఆ తులసితో ఆ యొక్క దివ్యమైనటువంటి మృత్తికను ఆరాధనం చేసి ఫల సమర్పణం చేసి ఆ యొక్క దివ్య హరిత వస్త్రాన్ని చక్కగా బంధనం చేసి దాన్ని తీసుకువెళ్ళి మృత్ సంగ్రహణానికి అంకురారోపణానికి వినియోగించుకుంటారు. అంటే మృత్సంగ్రహణము అని అంటే మృత్తికను స్వీకరించడం. పవిత్రమైన ప్రదేశంలో మృత్తికను స్వీకరించారు. దాన్ని భూమాదేవి యొక్క రూపాన్ని వేశారు. అందులో వక్షోభాగాన్ని, జగన భాగాన్ని మంత్రపూర్వకంగా భూమా సూక్తంతో ఆ దేవతను ఆరాధన చేస్తూ స్వీకరించారు. స్వీకరించినటువంటి మృత్తికలో ఇప్పుడు చంద్రుని సాక్షిగా అంకురారోపణం చేస్తారు. పవిత్ర ఉత్సవములు అనేటువంటివి ఆలయంలో జరిగేటువంటి జాత అజ్ఞాత దోషాలను తొలగించేటువంటివి. కనుక జ్ఞాతాజ్ఞాత దోషాలు అవి భక్తుల వల్ల లేదా ఆలయంలో ప్రవేశించినటువంటి వారి వల్ల జరుగుతూ ఉంటాయి. అంటే మనకు ఒక పురుడు, మైలు ఇత్యాదులు వచ్చినటువంటివి ఎక్కడో దూర ప్రాంతముల్లో మన బంధువుల వల్ల ఏర్పడినటువంటివి మనకి తెలిసేటువంటి విషయం ఉండదు. అటువంటి క్షణంలో ఆలయంలో మనం ప్రవేశించడం వల్ల ఆలయం యొక్క శక్తికి కొంత న్యూనత కలుగుతుంది. ఆ యొక్క అన్యూనాతిరిక్తమైనటువంటి క్షేత్రంలో పరమేశ్వరుడైనటువంటి శ్రీ వెంకటేశ్వర స్వామి కలియుగ ప్రత్యక్షం వైకుంఠనాథుణ్ణి దర్శించడానికి అనుగుణంగా ఆ దేవాలయం యొక్క శక్తి ఇనుమడించాలి. అందుకని చెప్పి ఈ యొక్క పవిత్రోత్సవాలు శతాబ్దాలుగా ఈ తిరుమల క్షేత్రంలో సహస్రాబ్దాలుగా నిర్వహిస్తూ ఉన్నారు వైఖానస భగవత్ శాస్త్రోక్తంగా. ఈ పవిత్రోత్సవాల్లో ఈ అంకురారోపణం కార్యక్రమాన్ని తిలకించడం అనేటువంటిది మహాభాగ్యం. ఎందుకంటే మృత్తిక మన యొక్క జీవనానికి ప్రధానమైనటువంటిది. ఈ పాంచభౌతికమైనటువంటి ప్రకృతిలో మృత్తిక యొక్క స్థానం లేదా పాంచభౌతికతను ఆధారం చేసుకుని బతుకుతూ ఉండేటువంటి జీవరాశి యొక్క శరీరంలో మృత్తిక యొక్క స్థానం ఇవి అనుపమానమైనవి, అద్వితీయమైనవి. కనుక అటువంటి మృత్తిక యందు భూమాదేవి యొక్క ఆరాధనంతో ఆమె యొక్క వక్షోభాగాల నుంచి, జగన భాగాల నుంచి స్వీకరించినటువంటి మృత్తికను మళ్ళా పూజించి పునఃపూజ చేసి దాన్ని పవిత్రంగా శిరస్సుపై ఉంచుకుని ఈ యొక్క యాగశాల యందు ఉంచి ఆ మృత్తిక యందు అంకురారోపణం చేయటం అంటే నవధాన్యాలను చక్కగా ఉంచటం అనేటువంటిది జరుగుతుంది. అవి చక్కగా ఉత్సవాంతం లోపల పచ్చగా మొలకెత్తితే పుష్ణామి చౌషధీ సర్వ సోమో భూత్వా రసాత్మక అని చెప్పి ఆ జగత్ప్రభు జగద్గురు అయినటువంటి భగవానుడు తెలియజేశాడు. కనుక ఆయన వాక్యానుసారంగా ఈ యొక్క మృత్తిక యందు అవి పచ్చగా మొలకెత్తుతాయి. ఆ చంద్రుని సాక్షిగా మొలకెత్తినటువంటి అంకురారోపణ కర్మ కనుక అది చక్కగా జరిగింది అని అంటే ఇంకా ఈ పవిత్రోత్సవాలు అవి యథాశాస్త్రీయంగా జరుగుతాయి అని చెప్పి. అంతేకాదు, వీటిని తిలకించడం వల్ల ఏ వంశం వారు లేదా ఏ గోత్రీకులు ఎక్కడైతే ఈ పవిత్రోత్సవ కార్యక్రమంలో అంకురారోపణం చక్కగా వీక్షిస్తారో వారికి, వారి వంశంలో వారికి, గోత్రంలో వారికి కూడా ఎప్పుడూ అన్నోదకాలకు లోటు ఉండదు అని చెప్పి ధర్మశాస్త్రాలు నిర్వచిస్తూ ఉన్నాయి. అంత మహిమాన్వితమైనటువంటి మృత్ సంగ్రహణము, ఆ మృత్ సంగ్రహణం అనేటువంటి దివ్యమైనటువంటి కర్మ అనంతరం జరిగేటువంటి అంకురారోపణాన్ని మనం శ్రీ వెంకటేశ్వర భక్తి ప్రసారాల మాధ్యమంగా ప్రత్యక్షంగా వీక్షిస్తూ ఉన్నాం. ఈ సింహవాహనాదులు ఇవన్నీ కూడా చక్కగా మనకి ఈ వాహన మండపాదుల్లో మనం దర్శించడం వైష్ణవ దేవాలయాల్లో పాడే విశ్వక్సేనుల వారి యొక్క రూపానికి మనం ఇప్పుడు ఆరాధన చేస్తున్నాం, ఆశ్రయణం చేస్తూ ఉన్నాం. అన్నమాచార్యులు వారు అది వచ్చే ఇది వచ్చే అచ్యుత సేనాపతి 10 దిక్కులకు ఇట్టే పారరో అసురులు అని అన్నారు. యస్యద్విరద వక్త్రాద్యా పారిషద్యా పరశతం విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనం తమాశ్రయే. శ్రీ మహావిష్ణువు వలె ఉండేటువంటి పంచ దివ్యాయుధధారి అయినటువంటి ఆ మహానుభావుడు సూత్రవతి జయ నాథుడైనటువంటి విశ్వక్సేనుడు. ప్రారంభించిన ఏ కార్యమైనా సరే నిర్విఘ్నంగా పరిసమాప్తం కావాలి అని అంటే విశ్వక్సేనుల వారి యొక్క సంపూర్ణ కృపా కటాక్షాలు కావాలి. ఆయన అసురదమనుడు, అంతేకాదు ఆయన ఆశ్రిత రక్షకుడు. అందుకే అభయ ముద్రతో ఎంత చక్కగా ఆయన విరాజిల్లుతూ ఉన్నాడు. ఆయనకు అందించినటువంటి ఆనందకర కర్పూర నీరాజనాన్ని అందుకున్నటువంటి భక్తులందరికీ కూడా ఎటువంటి కార్యక్రమమైనా సరే ప్రారంభించిన తరువాత అది నిర్విఘ్నంగా పరిపూర్ణమవుతుంది. అటువంటి దివ్య శక్తి సంపన్నుడు విశ్వక్సేనుడు. అసుర శిక్షణలో విష్ణుద్వేషులలో ఏమాత్రం ఆయన ఉపేక్ష వహించడు. తిరుమల తిరుపతి దేవస్థానం అదనపు కార్యనిర్వహణాధికారి శ్రీవారి శేషహారతిని అందుకుంటూ ఉన్నారు శ్రీమాన్ వెంకయ్య చౌదరి గారు. అలాగే ఆలయ ఇతర అర్చక బృందము అందరూ కూడా ఆ విశ్వక్సేనుల వారి యొక్క పద సమాశ్రయణంలో తమ జన్మ చరితార్థం చేసుకుంటూ ఉన్నారు. ఎన్నో జన్మల భాగ్యం శ్రీనివాసుని యొక్క ప్రత్యక్ష సేవలో పాలు పంచుకోవటం అనేటువంటిది. సకృత్ సేవయ నిత్య సేవా ఫలంత్వం ప్రయచ్ఛ ప్రయచ్ఛ ప్రభో వెంకటేశ అని చెప్పి ప్రార్థిస్తారు. అంటే స్వామి ఎప్పుడో క్షేత్రానికి వస్తాము, వెంకటాచలానికి వచ్చినటువంటి మేము చతుర్భుజుడైనటువంటి నీకు అంజలి ఘటిస్తాము, నీ యొక్క ఉత్సవాదుల్లో పాలు పంచుకుంటాము, ఇది సకృత్ సేవే ఇది. కానీ నిత్యము నిన్ను ఆరాధించేటువంటి వారు, నిత్యము నిన్ను జపించేటువంటి వారు, లేదా ధ్యానముందు నిన్ను నిరతము కూడా తమ దహరాకాశంలో నిలుపుకున్నటువంటి మహనీయులకి ఎంత ఫలం లభిస్తుందో అంత ఫలం మాకు కూడా వచ్చేట్లుగా చెయ్యి అని అన్నన్ స్వామి వారు ప్రార్థించారు. Oh.